नमो भगवते वासुदेवाय। अथ तृतीयस्कन्धः। अथ द्वादशोऽध्यायः। मैत्रेय उवाच इति ते वर्णितक्षत्तः कालाख्यः परमात्मनः महिमा वेदगर्भोद यथा स्राक्षिन्निबोध मे ससर्जाग्रेन्दतामि श्रमदत्तामि श्रमादिकृल् महामोहं च मोहं च तमश्चाज्ञानवृत्तयः दृष्ट्वा पापीयसीं सृष्टिं नात्मानं बह्वमन्यद भगवद्ध्यानपूतेन मनस्यान्यांस्ततोऽस्यजित् सनगं च सनन्दं च सनातनमधात्मभूः सनल्कुमारं च मुनीन् निष्क्रियानूर्ध्वरेतसः तान् भभाषे स्वभूः पुत्रान् प्रजासृजतः पुत्रकाः तन्नैच्छन्मोक्षधर्माणो वासुदेवः परायणाः श्रोवध्यादसुतैरेवं प्रत्याख्यातानुशासनैः क्रोधं दुर्विशहं जातं नियन्तुमुपचक्रमे धिया निग्रह्यमाणोऽपि भ्रुवोर्मध्यात् प्रजापतेः सद्यो जायत तन्मन्युः कुमारो नीललोकितः स वैरुरोध देवानां पूर्वजो भगवान् भवः नामानि कुरु मे धातः स्थानानि च जगद्गुरो इति तस्य वचः पात्मो भगवान् परिपालयन् अभ्यदात् भद्रया वाचा मारोदीत् सल्करोमि ते यदरोदि सुरश्रेष्ठ सोद्वेग इव बालकः ततस्त्वामभिधास्यन्ति नाम्ना रुद्र इति प्रजाः हृदिन्द्रियाण्यसुर्व्योम वायुरग्निर्जलं महि सूर्यचन्द्रस्तपश्चैव स्थानान्यग्रे कृतानि मे मन्युर्मनुर्महिनस्सो महान् शिवहृदध्वजः उग्ररेदा भवकालो वामदेवो धृतव्रतः धीर्वृत्तिरुनशनो मा च नियुत्सर् परिलाम्बिकाम् इरावती सुधा दीक्षा रुद्राण्यो रुद्रते स्त्रियः गृहाणैतानि नामानि स्थानानि च सयोक्षणः एभिसृज प्रजा बह्वीः प्रजानामसि यत्पतिः इत्यादिष्टः स गुरुणा भगवान् लीललोकितः सत्त्वाकृति स्वभावेन ससर्जात्मसमा प्रजाः रुद्राणां रुद्रसृष्टानां समन्दाद्ग्रसदां जगत् निशाम्यासङ्ख्यशो यूथान् प्रजापतिरशङ्गदाम् अलं प्रजाभिसृष्टाभिः इदिर्भिर्सुदुत्सत्तमा मया सह दन्दिभिर्दिशश्चक्षुर्भिरुल्बणैः तब आतिष्ठ भद्रं ते सर्वभूतसुखावहं तपसैव यथा पूर्वं स्रष्टा विश्वमिदं भवान् तपसैव परं ज्योतिर्भगवन्तमथोक्षजं सर्वभूतगुहावास अंजसा वन्दते पुमान् मैत्रेय उवाच एवमात्मभुवादिष्टः परिक्रम्य गिरां पतिः बाणमित्यमुमामन्त्र्य विवेश तपसेवनम् अधाभिध्यायदः सर्गं दशपुत्रा प्रजञ्जिरे भगवच्छक्तियुक्तस्य लोकसन्धानहेतवः मरीचिरत्यङ्गिरसौ पुलस्त्यः पुलः क्रतुः भृगुर्वसिष्ठो दक्षश्च दशमस्तत्र नारदः उत्सङ्गा नारदो जज्ञे दक्षो गुष्टात् स्वयंभुवः प्राणादसृष्टसञ्जातो भृगुस्त्वच्चिकराल् क्रतुः पुलहो नाभिदो जज्ञे पुलस्त्यः कर्णयो ऋषिः अङ्गिरामुखदोक्षणोधिर्मरीचिर्मनसोऽभवत् धर्मस्तना दक्षिणदो यत्र नारायण स्वयं अधर्म पृष्ठदो यस्मान् मृदुर्लोकभयङ्करः हृदि कामो भ्रुवक्रोधो लोभश्चादरस्तश्चाल् आस्वाद्वात् सिन्धवो मेधार् निर्दीपायोरखाश्रयः छायाया कर्दमो जज्ञे देवहूत्यापदि प्रभुः मनसो देहदश्चेदं जज्ञे विश्वकृतो जगत् वाजं दुहितरं तन्वीं स्वयंभूर्हरिति मनः अकामां चकमे क्षत्त सकाम इति न श्रुतं तमधर्मे कृतमतिं विलोक्यपितरं सुताः मरीचि मुख्या मुनयो विश्रम्भाल् प्रत्यबोधयन् नैतल्पूर्वै कृतं त्वद्य
न करिष्यन्ति चापरे यत्त्वं दुहितरं गच्छेरनिग्रहृत्यागजं प्रभुः तेजीयसामभिह्ये तन्न सुश्लोक्यं जगद्गुरो यद्वृत्तमनुतिष्ठन् वै लोकक्षेमाय कल्पते तस्मै नमो भगवते य इदं स्वेन रोचिषा आत्मस्थं व्यञ्जयामास स धर्मं पातुमर्हति स इत्थं गृणदः पुत्रान् पुरो दृष्ट्वा प्रजापतीन् प्रजापतिपतिस्तन्वं तद्याजव्रीडीतस्तदा तां दिशो जग्रहूर्घोरां निहारं यद्विदुस्तमः कदाचिद्ध्यायदस्रष्टुर्वेद आसं च दुर्मुखात् कथं स्रक्ष्याम्यहं लोकान् समवेतान् यथा पुरा चादुर्होत्रं कर्म तन्द्रुम् उपवेदनयै सह धर्मस्य पादाश्चत्वार तदैवाश्रमवृत्तयः विदुर उवाच स वै विश्वसृजामीशो वेदादिमुखदो सृजत् यद्यद्येनासृजद्देव तन्मे ब्रूहि तपोधन मैत्रेय उवाच ऋग्यजुषामाथर्वाख्यान् वेदान् पूर्वादिभिर्मुखैः शास्त्रमिज्यां सुधिस्तोमं प्रायश्चित्तं व्यधाक्रमात् आयुर्वेदं धनुर्वेदं गान्धर्वं वेदमात्मनः स्थापत्यं सासृजद्वेदं क्रमात् पूर्वादिभिर्मुखैः इतिहासपुराणानि पञ्चमं वेदमीश्वरः सर्वेभ्य एव वक्त्रेभ्य ससृजे सर्वदर्शनः षोडशयुद्धौ पूर्ववक्त्राल् पुरीष्यग्निष्टो तावथ आप्तोर्यामातिरात्रौ च वाजपेयं सगोन्दवं विद्यादानं तपः सत्यं धर्मस्येदि पदानि च आश्रमाश्च यदा सङ्ख्यमसृजत् सह वृत्तिभिः सावृतं प्राजपत्यं च ब्राह्मं चादबृहत्तदा वार्ता सञ्जयशालीन शिलोञ्ज इति वैगृहे वैखानसावालखिल्यं दुम्बराहेन पावने न्यासे कूडीचगः पूर्वं बह्वोदोहंस निष्क्रियौ अन्वीक्षिकी त्रयी वार्ता दण्डनीतिस्तदैव च एवं व्याहृदयश्चासन् प्रणवो ह्यस्य दह्रदः तस्योष्णिकाली गासीलोमभ्यो गायत्री च ततो विभो त्रिष्मु मांसस्तुरो नाहु अष्टुब्जगत्यस्त प्रजापतेः मज्जाया पङ्क्तिरुत्पन्ना बृहदी प्राणतो भवत् स्पर्शस्तस्या भवत् जीव स्वरो देह उदाहृतः ऊष्माणमिन्द्रियाण्याहुर् अन्धस्ता बलमात्मनः स्वरा सप्तविकारेण भवन्ति स्म प्रजापतेः शब्दब्रह्मात्मसस्तस्य व्यक्ताव्यक्तात्मनः परः ब्रह्मा बभाति विततो नानाशक्त्युपबृहन्हितः ततो परामुपदायास स्वर्गाय मनोददे ऋषीणां भूरिवीर्याणाम् अपि सर्गमविस्तृतं ज्ञात्वा तद्धृदये भूय चिन्तयामास कौरव अहो अद्भुतमेतन्मे व्यापृतस्यापि नित्यदां न खेन्द्यन्ते प्रजानूनं दैवमत्र विघातकम् एवं युक्तकृतस्तस्य दैवं चावेक्षदस्तदा कस्य रूपम् अभूद्वेदा यल्कायम् अभिचक्षते ताभ्यां रूपविभागाभ्यां मिथुनं समपद्यत यस्तु तत्र पुमांसो भूर्मनुस्वायम्भुवस्वराड् स्त्रियासी च रूपाख्या महिष्यस्य महात्मनः तदा मिथुनधर्मेण प्रजाखेदां बभूविरे स चापि शतरूपायां पञ्चापत्यान्यजीजनत् प्रियव्रतो तानपादौ तिस्रकन्याश्च भारत अकूतिर्देवकूतिश्च प्रसूतिरिति तत्सत्तमा आकूतिं रुचये प्रादात् कर्दमायतु मध्यमां दक्षायादात् प्रसूतिं च यदा आपूरितं जगत् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे द्वादशोऽध्यायः सर्वत्र गोविन्द नाम संकीर्तनं गोविन्द गोविन्द नारायण अखिल गुरो भगवन् नमस्ते।